ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यैः स्तवैर्वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। कृष्णात् परं किमपि तत्त्वमहं न जाने वंशी विभूषितकरान्नवनीरदात् पीताम्बरातरुणबिम्बफलाधरोषात् पूर्णेन्दुसुन्दरमुखाधरविन्दनेत्रात् कृष्णात् परं किमपि तत्त्वमहं न जाने। श्रीमद्भगवद्गीता। ओम श्री परमात्मने नमः। अथ प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकः पाण्डवाश्चैव किम कुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्यतां पाण्डुपुत्राणाम् आचार्य महतीं च मों व्यूढं द्रुपदपुत्रेण तव शिशेन धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्च गीतानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाय तान् निबोधति योत्तमं नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मस्य कर्णस्य कृपाश्च समितिञ्जयः अश्वत्थामा विकर्णस्य सौमदत्तिस्तथैव च अन्ये च बहवः शूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तुदमे तेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागम् अवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनहर्षं कुरु वृद्धः पितामहः शिवनाथं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खासवीर्यस्य पुणवानकगोमुखाः शैल्याभ्यान्यन्तः सशब्दस्तमुलोऽभवत् ततः श्वेतैर्हैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रददमतुः पाञ्चजन्य ऋषिकेशो देवदत्तं धनञ्जयः पूर्णं धर्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोष मणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्विकीश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खान् दद्मौ पृथक् पृथक् सर्वशो धातराष्ट्राणां हृदयानि विदारयत् नभश्च पृथिवीं चैव तुमुलोऽव्यनुनादयत् अथ व्यवस्थितान् दृष्ट्वा धातराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यमे पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुनोवाच सेनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युत यावदेतान् निरीक्ष्यहं योद्धुकामान् अवस्थितान् कैर्मया सह योद्धव्यमस्मिन् रणसमुद्यमे योत्स्यमानानवेक्ष्यहं य एतेऽत्र समागतः धातराष्ट्रस्य दुर्बुद्धेर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषिकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुर्वन्ति तत्र पश्यस्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातॄन् भ्रातॄन् पुत्रान् पौत्रान् सखींश्च तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् नमस्थितान् कृपया परयाविष्टो विषीदं निदमब्रवीत् अर्जुनोवाच दृष्ट्वेमं स्वजनं कृष्णायुत्सं समुपस्थितम् सीदन्ति मम गात्राणि मुखं च परिशुष्यति व्यपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संस्थेय हस्तात्वक्त्वैव परिदह्यते न तु शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो नुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च तैमेव चितायुते प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्राः तथैव च पितामहः मातुलः श्वशुरः पौत्रः श्यालः सम्बन्धिनस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अभित्रैलोक्य राज्यस्य हेतुः किं नु मही कृते निहत्य धातराष्ट्रान्नः का प्रीतिः स्यात् जनार्दन पापमेवाश्रये तस्मान् हत्वैतानाथतायिनः तस्मान्नार्हः वयं हन्तुं धातराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं वक्ता सुखिनः स्याम माधव यदपेते न पश्यन्ति लोभोपहत चेतसा कुलक्षये कृतं दोषं मित्रद्रोहे च पातकं कथं न ज्ञेयमस्माभिः पापादस्मान् निवर्तितो कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दनं कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः
धर्मे नष्टे कुलं कृष्ण अधर्मो विभवात्युत अधर्मा विभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदका क्रियाः दोषैरेतैः कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्मः च शाश्वतः उच्छन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवति इत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमोद्यतः यदि माम प्रतीकारम् अशस्त्रं शस्त्रपाणयः धातराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः शङ्खे रथोपस्थौ उपाविशत् विश्रीसहस्रं चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुन विषाद योगो नाम प्रथमा श्री परमात्मने ओम श्री परमात्मने नमः अथ द्वितीयोऽध्याय संजय उवाच तं तथा कृपयाविश्य मत्स्यपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः श्रीभगवानुवाच कुतस्त्वा कस्मलमिदं विषमे समुपस्थितम् अनार्जुष्टमश्वर्यमकीर्तिकरमर्जुन क्रव्यमास्मगमः पार्थ नैतद्वैवोपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तप कथं विषमां संख्ये द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजार्हः परिशोधन गुरु न त्वायि महानुभावान् श्रेयो भोक्तुं वैषमपि इह लोके अत्वार्थकामांस्तु गुरुर्निहैव भुञ्जीय भोगान् रुधिरः प्रदिरान् न चेत् विद्मः कतरन्नो गरीयो यर्वाजयम यदि वा नो जयेयुः यादेव हत्वा न जिजीविषामस्तेव सितः परमुखे धातुराष्ट्रः कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यश्रेयस्या निशितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नो न हि प्रपश्यामि ममापनुद्यादि यशोकमोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृतं राज्यं सुराणामपि चाधिपत्यं संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप यन्नयोत्स इति गोविन्दं मुक्त्वा तूष्णीं बभूवः तमुवाच ऋषिकेशः प्रसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः श्रीभगवानुवाच अशोच्यानन्द शोचस्तुं प्रज्ञावादां सभाससे गतासु न गतासुश्च नानुशोचन्ति पण्डिताः नत्वेवाहं जातुनाशं न त्वं नैवे जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परं देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरः प्राप्तिर्धीरस्तत्र न मोह्यते मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायिनो नित्यास्तां स्थितिः च भारत यमेन व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं स्वमितत्वाय कल्पते नासतो विदिते भावो नाभावो विदिते शतः उभयोरपि दृष्टोऽन्तस्तत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वमिदं ततं विनाशमुपयस्यास्य न कश्चित् कर्तुमर्हति अन्तवन्त इमे देहा नित्यशोक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्मात् द्वितीयस्व भारत य एनं व्यति हन्तारं यस्यैनं मन्यते हतं उभौतौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकम् भाषांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि नैनं छिन्नन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेयन्त्यापो न शोषयति मारुतः अच्छेद्योऽयमदाह्योऽयम् अक्लेद्यो श्वसे एव च नित्यः सर्वगतः स्थाणुरुचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मनुष्यस्मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहारेऽर्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तञ्जनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवत् वदति तथैव चान्यः आश्चर्यवत् चैनमन्यः शृणोति श्रुत्वा वेदं वेद न चैव कश्चित् देहि नित्यमबध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्माधियुधा श्रेयोन्य क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमुपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम् अथ चेतुमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां समाविदस्य च कीर्तिर्मरणादतिरिच्यते भयाद्रणादुपरतं वसन्ते त्वं महारथाः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्य बादांश बहून् वरिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं तथो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे मह्यं तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभालाभो जया जयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि ईशा ते भीता साङ्ख्ये बुद्धिर्यो
योगे तिमां शृणु बुद्ध्या युक्तो या पार्थ कर्मबन्धं प्रहास्यसि नेहाभिकरुणा सोऽस्ति प्रतिभायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिरेकया कुरु नन्दन बहुशाखायनन्ताश्च बुद्धयो व्यवसायिनः याइमा पुष्पतां वाचं प्रवदन्त्यभिभाषितः वेदवादरतः पाठं नान्यदस्ति इति वादिनः कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेष बहुलां भोगैश्वर्य गतिं प्रति भोगैश्वर्य प्रसक्तानां तया अपहृत्य चेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रैगुण्यविषया वेदा निश्चयगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानर्थ उदपाने स्रवतः सम्पृतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते सङ्गोऽस्तु कर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जयः सिद्धिसिद्ध्यो समो भूत्वा समत्वं योगो उच्यते द्विरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जयः बुद्धौ शरणमन्विष्य कृपणः फलहेतवः बुद्धियुक्तो जहाति हो उभयसु कृतदुष्कृते तस्माद् योगायुज्यस्व योगकर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जनबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयं यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं स्वतव्यस्य सुतस्य च श्रुतिभिः प्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशवस्थितधिः किं प्रवासेत किमासीत व्रजेत किं श्रीभगवान् उवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनैवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्थितः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नवीस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो हि विकौन्तेय पुरुषस्य विपासितः इंद्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे यशेन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यातो विषयान् पुंसः सङ्गस्तेषु उपजायते सङ्गात् सञ्जायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते रागद्वेषवियुक्तस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासु बुद्धिः परिवर्तिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न च भावायतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यन्मनोनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसे तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यानि सहस्रभूतानां तस्यां जागति संयमी यस्यां जागति भूतानि सा निशा पश्यतो मुनेः आपूर्यमाणमचलप्रदेशं समुद्रमापः प्रविशन्ति यद्वद् तद्वत् कामायं प्रविशन्ति सर्वे शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमां सरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मस्थितिः पार्थ नैनां प्रापि विमोह्यते स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमिच्छति ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयः ओम श्री परमात्मने नमः अथ तृतीयोऽध्यायः अर्जुनोवाच ध्यायसि चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशवज्ञानशरणे भवाकेन बुद्धिं मोहयसि ममे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम् श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानं कर्मयोगेन योगिनां न कर्मणां मनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठन्त्य कर्मकृत्कार्यते ह्यवसः कर्म सर्वः प्रकृतिजैर्गुणे कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते यस्तेन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरे यात्रापि च ते न प्रसिद्धेत कर्मणः यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर स यज्ञः प्रजाः सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यद्वा मेषभोस्त्विष्टकामधो देवान् भावयतः अनेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यत इष्टान् भोगान् यो देवान् दास्यन्ते यज्ञे भावितः तैर्दत्तान् प्रदायैतो यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषये भुञ्जते ते तु हं पापा ये पचन्त्यात्मकारणात् अन्नात् भवन्ति भूतानि पर्जन्यात् धनसम्भवः यज्ञात् भवति पर्जन्यो यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षर समुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं
प्रवर्तितं चक्रं नानुवर्तयति हयः अघायुरिन्द्रियारामो मोघं पातु स जीवते यस्मात् मरतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टस्तस्य कार्यं न विद्यते तुल्यैव तस्य कृतेनार्थं न कृतेनेह कश्चन न चास्य सर्वभूतेषु क्वचिदर्थव्यपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो याचरन् कर्म परमाप्नोति पुरुषः कर्मणैव संसिद्धिमा स्थिता जनकादयः लोकसङ्ग्रहमेवापि संस्पश्यन् कर्तुमर्हसि यद्यदाचरति श्रेष्ठस्तत्तदेवेतरो जनः स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन नानावाप्तमवाप्तव्यं वर्त एव च कर्मणि यदि ह्यहं न वर्तेयं जातु कर्मणि तन्द्रितः मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहं शंकरस्य च कर्ता स्यामुको हन्यामि महाप्रजा सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वांस तथा सक्तः श्रीकेषु लोकसङ्ग्रहं ज्ञान बुद्धिभेदं जनयेत् ज्ञानं कर्म संगिना जोषयेत् सर्वकर्माणि विद्यान्युक्तः समाचरन् प्रकृतेः क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्ताहमिति मन्यते तत्तु महाबाहो गुणकर्म विभागः गुणागुणेषु वर्तन्त इति मत्वा न सज्जते प्रकृतिर्गुणसम्मूढा सज्जन्ते गुणकर्मसु तान् कृष्णविदो मन्दान् कृष्ण भिन्न विचालय मयि सर्वाणि कर्माणि सन्स्याध्यात्मचेतसा निराशे निममो भूत्वा युध्यस्व विगतज्वरः एवं मतमिदं नित्यम् अनुतिष्ठन्ति मानवाः सदावन्तो न शूयन्तो मुच्यन्ते तेऽपि कर्मभिः एते तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढास्तन् विद्धि नष्टा न चेतसा सदृशं चेष्टे स्वस्यः प्रकृतिर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहः किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तैर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुनोवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः छन्न प्रभाषणीय बलादेव नियोजितः श्री भगवान वाच कामयेश क्रोधयेश रजोगुण समुद्भवः महासनो महापापं विद्येन मिह वैरिणं धूमेनाव्रियते बन्धिर् यथा दर्शो मलेन च यथोल्बेनावृतो गर्भस्तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पूरेण नलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहय तेष ज्ञानमावृत्य देहिनं तस्मात् त्वमिन्द्रियाणि आदौ नियम्य भरतर्षभ पापानं प्रदहेन ज्ञान विज्ञान नाशनम इंद्रियाणि पराणि आहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धे परतस्तुता एवं बुद्धे परं बुद्ध्वा संस्थात्मानमात्मना जय शत्रु महाबाहो कामरूपं दुरासरम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण संवादे कर्मयोगो नाम तृतीय ओम श्री परमात्मने नमः अथ चतुर्थोऽध्यायः श्री भगवान वाच इमं विवस्वते योगं प्रोक्तवानहम् अभ्यं विवस्वान् मन्वे प्राह मनरीक्षा कवे ब्रवीत् एवं परम्परा प्राप्तमिमं राजर्षयो विदुः सकालेन्द्रियमता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यम् एतदुत्तमम् अर्जुनोवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति श्री भगवान वाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेद परन्तप नाजोऽपि सन्नपि आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय समभामि युगे युगे जन्म कर्म च मे दिव्यमेवं यो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति स्वार्जुन वीतरागभय क्रोधा मन्मया ममोपाश्रितः बहवो ज्ञानतपसा पूता मद्भावमागतः यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्तमानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां सिद्धिं यजन्त यः देवताः क्षिप्रमिमानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययं न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मामेवभिजानाति कर्मभेद न स वद्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् पूर्वैः पूर्वतरं कृतं किं कर्मेति कवयो प्रथमोहितः तत्ते कर्म प्रवक्ष्यामि यद् ज्ञात्वा मोक्षसे शुभाः कर्मणो ह्यपि बोधव्यं बोद्धव्यं च विकर्मणः अकर्मणस्य बोद्धव्यं गहना कर्मणो गतिः कर्मण्य कर्म यः पश्येत् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्ण कर्म कृत् येषु सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्नि तदकर्माणं तमाहुः पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्येव प्रवृत्तोऽपि नैव किञ्चित् करोति सः
निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नाप्नोति किल विषम् यदृशालाव सन्तुष्टो द्वन्द्वातीतो विमत्सरः समः सिद्धावसिद्धौ च कृत्वापि न निबध्यते गतसङ्घर्षमुक्तस्य ज्ञान गतसङ्घर्षस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मविद्येन गन्तव्यं ब्रह्मकर्म समाधिना तमेवापरे यज्ञं योगिनः परिभाषते ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यन्ये सौम्यमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि च परे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञानयज्ञ यतः संसितव्रतः अपाने जुह्वति प्राणं प्राणेपानं तथा परे प्राणापानगतिरुद्ध प्राणायामपरायणः अपरे नियताहारः प्राणं प्राणेषु जुह्वति सर्वे प्रेते यज्ञविदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृत भुजो यान्ति ब्रह्म सनातनं नायं लोकोष्ठे यज्ञस्य कुतोऽन्यः कुरुषोत्तम एवं बहुविधा यज्ञ वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञाता विमोक्षसे श्रेयान् यज्ञात् ज्ञान यज्ञः परन्तप सर्वं कर्माखिलं पाठ ज्ञाने परिसमाप्यते तद्विद्धि परिपादेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्वदर्शिनः ये ज्ञात्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि शेषेण द्रक्ष्यसि आत्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृतमः सर्वं ज्ञानप्लवेनैव वृजनं सन्तरिष्यसि यथैदांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तस्यं योगस्य सिद्धः कालेनात्मनि विन्दति सदावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्धा परां शान्तिं मतिरेणाधिगच्छति अज्ञासादानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मात् ज्ञानसम्भूतं हृत्स्थं ज्ञानाशिनात्मनः क्षिप्रेण संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञान कर्म संन्यास योगो नाम चतुर्धा ओम श्री परमात्मने नमः। हरि ओम तत्सत् इति चतुर्थोऽध्यायः हरि ओम तत्सत् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मंत्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य शिवा पद्मनाभ स्वामी महाराज की जय भगवान नारायण भगवान की जय श्री वेंकटेश्वर भगवान की जय रामनाथ भगवान की जय मीनाक्षी देवी की जय श्री वेंकटेश्वर भगवान की जय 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 श्री राधे श्याम।